अपुत्राः पुत्रिणः सन्तु, पुत्रिणः सन्तु पौत्रिणः, अधना सधना सन्तु, सज्जनाः सन्तु निर्भयाः। अन्वयः पुत्रिणः पुत्रयुक्ताः, अधनाः निर्धनाः, सधनाः धनिकाः। लोके पुत्ररहिताः पुत्रं प्राप्नुवन्तु, ये पुत्रवन्तः सन्ति ते पौत्रान् प्राप्नुवन्तु, निर्धनाः धनिका भवन्तु, सज्जनाः भयरहिताः भवन्तु। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। मूर्खपुत्रा न श्रेष्ठा। धन्यवादः।